श्रीमन्नारायणीयम् अथ 31 दशकम् बलिदर्पशमनम् त्रिविक्रमावतारवर्णनम् प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वतापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितं विप्रसूनो वदत्वं वित्तं भक्तं भवनमवने वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितान् प्रार्थयामासितत्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह कियाचसे बालिसस्त्वं सर्वां भूमिं वृणु किममुने त्यालपत्वां सदृप्यन् यस्माद्दर्पात् त्रिपदपरिपूज्य क्षमक्षेप वादान् बन्धन् चासा अवगमद तदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामे ततोऽयं दैत्याचार्यै स्तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेवा बभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदैतया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोयपूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वानि मुमुचुरुषयः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधदवधी कृत्य विश्वाण्डभाण्डं श्रीहरिये नमः सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसिचदपुना यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुनमृते केचरैरुत्सवेऽस्मिन् भेरीर्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्रार्थिता स्मः
किं वो युद्धैरिति बलिगिरा तेतपातालमापुः पासैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकन् दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवित्वाम् दर्पोचिज्ञै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिवविजयी वासवत्वं च पश्चात् मत्स्यायुज्यं भज च पुनरीत्यन्वगृह्णा बलिन्तं विप्रैसन्ता नितमकवर पाहि वातालयेश श्रीकृष्णशरणं मम सर्वत्र गोविन्द नामसङ्कीर्तनं गोविन्द